ॐ श्री गणेशाय नमः। ॐ श्री गुरुमण्डलाय नमः। अथ श्री ललिता सहस्रनाम स्तोत्रम्। अथ पूर्वभाग। अगत्स्य उवाच। अश्वानन महाबुद्धे सर्वशास्त्र विशारद कथितं ललिता देव्या चरितं परमाद्भुतम्। पूर्वं प्रादुर्भवो मातु ततः पट्टाभिषेचनं भण्डासुरवधश्चैव विस्तरेण त्वयोदितः वर्णितं श्रीपुरं चापि महाविभवविस्तरम्। श्रीमत्पञ्चादशाक्षर्या महिमा वर्णितस्तथा षोडन्यासादयो देव्या न्यासखण्डे प्रकीर्तिताः। अन्तर्यागक्रमश्चैव बहिर्यागक्रमस्तथा महायागक्रमश्चापि पूजाखण्डे समीरिताः। पुरश्चरणखण्डे तु जपलक्षणमीरितम्। होमखण्डे त्वया प्रोक्तो होमद्रव्यविधिक्रमः। चक्रराजस्य विद्याया श्रीदेव्या देशिकात्मनोः रहस्य खण्डितात्म्यं परस्परमुदीरितम्। स्तोत्रखण्डे बहुविधः स्तुतयः परिकीर्तितः। मन्त्रिणी दण्डिनी देव्यो प्रोक्ते नाम सहस्रके। न तो श्रीललिता देव्यः प्रोक्ते नाम सहस्रकम्। तत्र मे संशयो जातो हयग्रीव दयानिधे। किं वा त्वया विस्मृतं तज्ज्ञात्वा वा समुपेक्षितम्। मम वा योग्यता नास्ति श्रोतुं नाम सहस्रकम्। किमर्थं भवता नोक्तं तत्र मे कारणं वद। सुत उवाच। इति पृष्टो हयग्रीवो मुनिना कुम्भजन्मना प्रहृष्टो वचनं प्राह तापसं कुम्भसम्भवम्। श्रीहयग्रीव उवाच। लोपामुद्रापते अगत्स्य सावधानमना शृणु। नाम्नां सहस्रयन्नोक्तं कारणं तद् वदामि ते। रहस्यमिति मत्वाहं नोक्तं वास्तेन चान्यथा। पुनश्च पृच्छते भक्त्या तस्मात् तत्ते वदाम्यहम्। प्रियाशिष्याय भक्ताय रहस्यमपि देशिकः। भवता न प्रदेयं स्यादभक्ताय कदाचन। न सठाय न दुष्टाय न विश्वासाय कर्हिचित्। त्रिमातृभक्तियुक्ताय श्रीविद्याराजवेदिने उपासकाय शुद्धाय देयं नाम सहस्रकम्। यानि नाम सहस्राणि सद्यसिद्धिप्रदानि वै। तन्त्रेषु ललिता देव्यास्तेषु मुख्यमिदं मुने। श्रीविद्येव तु मन्त्राणां तत्र कादिर्यथा परा। पुराणां श्रीपुरमिव शक्तीनां ललिता यथा। श्रीविद्योपासकानां च यथा देवो परशिव। तथा नाम सहस्रेषु वरमेत प्रकीर्तितं। यथाश पठनं देवी प्रियते ललिताम्बिका। अन्यनाम सहस्रस्य पाठान्न प्रीयते तदा। श्रीमातुः प्रीतये तस्मादनिशं कीर्तयेदिदम्। बिल्वपत्रेश्चक्रराजे अर्चने ललिताम्बिकां। पद्मेर्वा तुलसी पुष्पैरेभि नाम सहस्रकैः। सद्य प्रसादं कुरुते तस्य सिंहासनेश्वरी। चक्राधिराजमभ्यर्चं जप्त्वा पञ्चदशाक्षरीं। जपान्ते कीर्तये नित्यमिदं नाम सहस्रकम्। जपपूजाद्यसक्तस्य पठे नाम सहस्रकम्। साङ्गार्चने साङ्गजपे यत्फलं तद्वाप्नुयात्। उपासने स्तुतिरन्या पठेदभ्युदयो हि सः। इदं नाम सहस्रं तुं कीर्तये नित्यकर्मवत्। चक्रराजर्चनं देव्या जपो नाम्नां च कीर्तनं। भक्तस्य कृतमेतावद् अन्य अभ्युदयं विदु। भक्तस्यावश्यकम् इदं नाम सहस्रकीर्तनं। तत्र हेतुं प्रवक्ष्यामि शृणु त्वं कुम्भसम्भव। पुरा श्रीललिता देवी भक्तानां हितकाम्यया वाग्देवी वशिनी मुख्या समाहूयेदमब्रवीत्। वाग्देवता वशिन्याद्या शृणुध्वं वचनं मम। देवी उवाच। भवत्यो मत्प्रसादेन प्रोल्लसद्वाग्विभूतयः। भक्तानां वाग्विभूतिश्च प्रदाने विनियोजितः। चक्रराज रहस्यज्ञा मम नाम परायणः। मम स्तोत्रविधानाय तस्मादाज्ञापयामि वः। कुरुध्वमङ्कितं स्तोत्रं मम नाम सहस्रकम्। येन भक्तेः स्तुताया मे सद्य प्रीतिपरा भवेत्। श्रीहयग्रीव उवाच। इत्याज्ञाप्ता वचो देव्य श्रीदेव्या ललिताम्बया रहस्ये नामभिर्दिव्यश्चक्रस्तोत्रम् अनुत्तमम्। रहस्य नाम साहस्रमिति तद्विश्रुतं परम्। ततः कदाचित् सदसि स्थित्वा सिंहासनेऽम्बिकः स्वसेवावसरं प्रादात् सर्वेषां कुम्भसम्भव। सेवार्थमार्गतास्तत्र ब्रह्माणि ब्रह्मकोटयः लक्ष्मीनारायणानां च कोटयः समुपागता। गौरी कोटिसमेतानां रुद्राणामपि कोटयः मन्त्रिणी दण्डिनी मुख्या सेवार्थं या समागतः। शक्तयो विविधाकारास्तास्तां संख्या न विद्यते। दिव्योगा मानवोगाश्च सिद्धोगाश्च समागतः। तत्र श्रीललिता देवी सर्वेषां दर्शनं ददौ। तेषु द्रष्टोपविष्टेषु शिवे स्वे स्थाने यथाक्रमम्। ततः श्रीललिता देवी कटाक्षाक्षेपचोदिता उत्थाय वसिनी मुख्या बद्धाजलिपुटास्तदा अस्तु वनाम साहस्रे स्वकृते ललिताम्बिकाम्। श्रुत्वा स्तवं प्रसन्ना भो ललिता परमेश्वरी। ते सर्वे विस्मयं जगमुये तत्र सदसि स्थिता। ततः प्रोवाच ललिता सदस्यान् देवतागणान्। देव्युवाच ममाग्नयेव वाग्देव्यश्चक्रस्तोत्रम् अमुत्तमम्। अङ्कितं नामभिर्दिव्यर्मम प्रीतिविधायकैः। तत्पठद्यं सदा यूयं स्तोत्रं मत्प्रीतिवृद्धये। प्रवर्तयद्यं भक्तेषु मम नाम सहस्रकम्। इदं नाम सहस्रं मे यो भक्तः पठते सुकृत। स मे प्रियतमो ज्ञेयस्तस्मै कामान् ददाम्यहम्। श्रीचक्रे मासमेभ्यर्च जप्त्वा पञ्चदशाक्षरीम्। पश्चात् नाम सहस्रं मे कीर्तयेन्मम तुष्टये। मामर्चयतु वा मा वा विद्यां जपतु वा न वा। कीर्तये नाम सहस्रमिदं मत्प्रीतये सदा। मत्प्रीत्या सकलान् कामान् लभते नात्र संशयः। तस्मान्नाम सहस्रं मे कीर्तयध्वं सदादरात्। इति श्रीललितेशानि शास्ति देवान् सहागुणान्। श्रीहयग्रीव उवाच। तदाज्ञया तदारभ्य ब्रह्म विष्णु महेश्वरः शक्तयो मन्त्रिणी मुख्या इदं नाम सहस्रकम्। पठन्ति भक्त्या सततं ललिता परितुष्टये। तस्मादवश्यं भक्तेन कीर्तनीयम् इदं मुने। आवश्यकत्वे हेतुस्ते मया प्रोक्तो मुनीश्वर। इदानीं नाम सहस्रं वक्ष्यामि श्रद्धया शृणुः। ॐ श्री ब्रह्मांड पुराणे उत्तरखंडे श्री हयग्रीवगत संवादे श्री ललिता सहस्रनाम स्तोत्र पूर्वभागो नाम प्रथमोऽध्याय। श्रीमा ललिताम्बिकार्पणमस्तु। ॐ श्रीमा दुर्गा पराम्बार्पणमस्तु। ॐ अथ श्रीललिता सहस्रनाम स्तोत्रम्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीहयग्रीव उवाच। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता। उद्यद्भानु सहस्राभा चतुर्बाहो समन्विता। रागस्वरूपपाषाढ्या क्रोधाङ्काराङ्कुशोज्ज्वला। मनोरूपेक्षुको दण्डा पञ्चतन्मात्रसायका। निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला। चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा। कुरुविन्दमणिश्रेणी कनत्कोटिरमण्डिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मुखचन्द्रकलङ्काभमृगनाभिविशेषिका। वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका। वक्त्रलक्ष्मीपरिवाह चलन्मीनाभलोचना। नवचम्पकपुष्पाभनासादण्डविराजिता। ताराकान्तितिरस्कारी नासाभरणभासुरा। कदम्ब मञ्जरी क्लुप्त कर्णपूर मनोहरा ताटङ्कयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभावि कपोलभुः नवविद्रुमबिम्बश्रीन्यक्कारि दर्शनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरविटिकामोद समाकर्षि दिगन्तरा निज संलाप माधुर्य विनिर्वर्तित सकच्छपि मन्दस्मित प्रभापूर मज्जत कामेश मानसा अनाकलित सादृश्य चिबुक श्री विराजिता कामेश बद्धमाङ्गल्य शूत्रसोपितकन्धरा कनकाङ्गदकेयूर कमनीय भुजान्विता रत्नग्रेवेय चिन्ताकलोलमुक्ता फलान्विता कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनी नाभ्यालवालरोमाली लताफलकुचद्वयी लक्ष्यरोमलताधारता समोनेय मध्यमा स्तनभारदलन्मध्य पट्टबन्धवलित्रया अरुणारुण वस्त्रभास्वत कटितटी रत्नकिङ्किणिकारम्य रसनादामुभूषिता कामेश ज्ञात सौभाग्य मार्दवोरुन्द्वयानिता माणिक्य मुकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरतूणा भजङ्गिका गुडगुल्फा कुर्म पृष्ठ जविष्णु प्रपदान्विता नख दीदिति सच्छन्न नमज्जन तमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा सिज्जान मणिमज्जीर मण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्य सेवधिः सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरु शृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिग्रहन्तस्था पञ्चब्रह्मासनस्थिता महापदमाटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्गात स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धोरव्रजसेविता अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुध परिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता किरीचक्ररथारूढ दण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्त वह्नि प्राकार मध्यगा भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षण सुमुत्सुका भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विषङ्गवदतोषिता विशुक्र प्राणहरण वाराहि वीरनन्दिता कामेश्वर मुखालोक कल्पित श्रीगणेश्वरा महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणी कराङ्गुलीनखोत्पन्न नारायण दशाकृतिः महापाशोपतास्त्राग्नि निर्दग्धा सुरसैनिका कामेश्वरास्त्र निर्दग्ध सबण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा हरनेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः श्रीमद्वाग्भवकूटैक स्वरूप मुख पङ्कजा कण्ठादः कटिपर्यन्त मध्यकोट स्वरूपिणी शक्तिकूटेकतापन्यकट्यधोभागधारिणी मूलमन्त्रात्मिका मूलकुटत्रय कलेवरा कुलामृते करसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा मूलाधारे कनिलिया ब्रह्मग्रन्थि विभेदिनी मणिपुरान्दरोदिता विष्णुग्रन्थि विभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थि विभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तडिलता समरुचिः षट्चक्रोपरि संस्थिता। महाशक्तिकुण्डलिनी विसतान्तो तनीयसी। भवानी भावना गम्या भवारण्यकुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी। भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा। शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरच्चन्द्र निभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवन्द्या निरन्तरा। निष्कारणा निष्कलङ्का निरोपाधिर्निरीश्वरा। निरागारागमथनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निसंशया संशयग्नि निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नासा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तोला नीलचीकूरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार शमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महेश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुःषष्ट्युपचाराढ्या चतुःषष्टिकलामयी। महाचतुःषष्टिकोटियोगिनी गणसेविता। मनोविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराज निकेतना। पार्वती पद्मनयना पद्मराग समप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानधनरूपिणी। ध्यानध्यात्रोधेयरूपा धर्माधर्म विवर्जिता। विश्वरूपा जागरणी स्वप्नति तेजसात्मिका। सुप्ता प्रज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधान करीश्वरी। सदा शिवानुग्रहदा पञ्चकृत्य परायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावली। सहस्र शीर्षवदना सहस्राक्षी सहस्रपात्। आब्रह्म कीटजननी वर्णाश्रम विदायिनी। निजाज्ञारोपनिगमा पुण्या पुण्यफलप्रदा। श्रुति सीमन्त सिन्दूरी कृतपादाब्जदोलिका। सकलागम सन्दोह सुक्ति सम्पुटमुक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिका नादिनिधना हरिब्रह्मेन्द्र सेविता। नारायणी नादरूपा नामरूप विवर्जिता। हरिङ्कारी ह्रीमती हृद्या हेयोपादेय वर्जिता। राजराजाशिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणतकिङ्किणी मेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसग्नि रामा रमणलम्पटा। काम्या कामकलारूपा कदम्ब कुसुमप्रिया। कल्याणी जगति कन्दा करुणा रससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वादिका वेदवन्द्या विन्ध्याचल निवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता। विजया विमला वन्द्या वन्दारोजनवत्सला। वाङ्गवादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाश विमोचिनी। संहृता शीर्षपाखण्डा सदाचार प्रवर्तिका। तापत्रयाग्निसन्तप्त समाह्लादन चन्द्रिका। तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तत्पदलाक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूत ब्रह्माध्यानन्द सन्ततिः। परा प्रत्यकचित्तिरूपा पश्यन्ति परदेवता। मध्यमा वैखरीरूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतघ्ना कामपूजिता। शृङ्गार रससम्पूर्णा जया जालन्धरस्थिता। ओडियाण पीठनिलया बिन्दुमण्डलवासिनी। रहो याग क्रमाराध्या रहस्तर्पणतर्पिता। सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्ग देवतायुक्ता षड्गुण्य परिपूरिता। नित्यक्लिन्ना निरूपमा निर्वाण सुखदायिनी। नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्या स्वरूपिणी। महाकामेशनयन कुमुदाह्लाद कौमुदी। भक्तहार्द तमोभेद भानुमद भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया सुप्रकाशा मनोवाचा मगोचरा। चिदशक्ति चेतनारूपा जडशक्ति जडात्मिका। गायत्री व्याहृति सन्ध्या द्विजवृन्द निषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीमा महिमा नित्य यौवना मदशालिनी। मदगुर्णी तरक्ताक्षी मदपाटलगण्डभुः। चन्दना द्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमार गणनाथाम्बा तुष्टिः पुष्टिमतिधृतिः। शान्तिः स्वस्तिमती कान्ति नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रुः शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धि चक्रनिलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादि प्रहरणा वदनैक समन्विता। पायसान प्रिया त्वक्स्था पशुलोक भयङ्करी। अमृतादि महाशक्ति संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। द्रंष्ट्रोज्ज्वलाक्षमालादि धरारुधिरसंसिता। कालरात्र्यादिशत्योगवृत्ता स्निग्धोदनप्रिया। महावीरेन्द्र वरदा राकिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रयसंयुता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुणान्न प्रीतमानसा। समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी। स्वादिष्टानाम्बुजगता चतुर्वक्त्र मनोहरा। शूलाध्यायोध संपन्ना पितवर्णातिगर्विता। मेदोनिष्ठा मधुप्रेता बन्दिन्यादि समन्विता। दद्यनासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रा अस्ति संस्थिता। अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गोदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। हरिद्रानेकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वोदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधा मतिरमेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजाशिता बन्धमोचनी बर्बरालका। विमर्शारोपिणी विद्या व्यदादि जगत्प्रसुः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्तरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्ष निषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधि नियन्त्री निखिलेश्वरी। मैत्र्यादिवासना लभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानधनरूपिणी। माध्वीपानालसा मत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणाल मृदुदोल्लता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकुटा कामकोटिका। कटाक्ष किङ्करीभूत कमला कोटिसेविता। शिरस्थिता चन्द्रनिभा भालस्तेन्दु धनुः प्रभा। हृदयस्था रवि प्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञ विनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी। गुरुर्मूर्तिः गुणनिधिः गोमाता गुहजन्मभुः। देवेशी दण्डिनी तिस्था दहराकाशरूपिणी। प्रतिपन्म्युखरा कान्ता तिथिमण्डलभूषिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्ति अमेयात्मा परमा पावना कृतिः। अनेककोटिब्रह्माण्ड जननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरीगन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागतीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला। अदृश्यादृश्यरहिता विज्ञात्री वेदवर्जिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्ति अजा जयत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्य स्वरूपिणी। बृहति ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहस्सेना भाव अभाव विवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राजवल्लभा। राजतकृपा राजपीठ निवेशित निजाश्रिता। राजलक्ष्मीः कोसनाथा चतुरंग बलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागर मेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधि विनिर्मुक्ता सदाशिव पतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादि समाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायण प्रीता नन्दिविद्या नटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रियालयकरी लज्जारम्भादिवन्दिता। भवदावसुधावृष्टिः पापारण्य दवानला। दौर्भाग्यतुलवातुला जराध्वान्तरविप्रभा। भाग्याब्धि चन्द्रिका भक्तचित्तकेकी घना घना। रोगपर्वतदम्बोली मृत्युदारु कुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डासुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गदा त्रिशुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गा पवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधरसा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यगरूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्ड भैरवाराध्या मन्त्रिणीन्यस्य राजदुः। त्रिपुरेशी जयसेना निश्चयगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधि काव्यकला रसघना रससेवधिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योति परं धाम परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्द्र विभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिणी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशतपीठरूपिणी। विशृङ्खला विविक्तस्था विरमाता वियत्प्रसुः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावगना भवरोगग्नि भवचक्र प्रवर्तिनी। छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी। उदार कीर्तिरोद्दाम वैभवा वर्णरूपिणी। जन्म मृत्यु जरा तप्त जन विश्रान्तिदायिनी। सर्वोपनिषद उद्घोष्ठा शान्त्यतीता कलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारण निर्मुक्ता कामकेली तरङ्गिता। कनत कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा राम सुधाश्रुतिः। संसार पङ्कनिर्मग्न समुद्धरण पण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमान स्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वब्रह्मणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनियोनिनिलया कुटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कर्म्या नादरूपिणी। विज्ञान कलना कल्या विदग्धा बेन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थ स्वरूपिणी। सामगान प्रिया सौम्या सदाशिव कुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापत्ति निवारिणी। स्वस्था स्वभावमधुराधिराधिरसमर्चिता चैतन्यार्घ्य समाराध्या चैतन्य कुसुमप्रिया सदोदिता सदा तुष्टा तरुण्यादित्यपाटला दक्षिणा दक्षिणाराध्याधरस्मेरम्बुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्य पददायिनी स्तोत्रप्रिया स्तुतिमती श्रुति संस्तुत वैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्दात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतेश्वर्या शर्मदा शम्भुमोहिनी धराधरा सुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुक कुसुम प्रख्या बाला लीला विनोदिनी सुमङ्गले सुखकारी सुवेषाढ्या सुवासिनी सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दो तर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिगुणगा अनगाद्भूतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशय ज्ञाता षडद्वादितरूपिणी अव्याज करुणामूर्तिरज्ञानध्वान्तदीपिका आबाल गोपविदिता सर्वानुलङ्घ्य शासना त्रिचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्य रूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां सहस्रकं जगुः। ॐ ॐ ॐ नमः शिवाय। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवगत्संवादे श्रीललिता सहस्रनाम स्तोत्रकथनं नाम द्वितीयोऽध्याय श्रीमाललिताम्बिकार्पणमस्तु। ॐ श्रीमा दुर्गा पराम्बार्पणमस्तु। ॐ श्रीललिता सहस्रनाम स्तोत्रम् उत्तरभाग। अथ फलश्रुतिः। श्रीहयग्रीव उवाच। रहस्यानां रहस्यं च ललिता प्रीतिदायकम् अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। सर्वरोगप्रशमनं सुखसम्पत्तिवर्धनं सर्व अपमृत्युशमनं कालमृत्युनिवारणं सर्वजरातिशमनं दीर्घायुष्यप्रदायकं पुत्रप्रदमपुत्राणां पुरुषार्थं प्रदायकम् इदं विशेषात् श्रीदेव्या स्तोत्रं प्रीतिविधायकं जपे नित्यं प्रयत्नेन ललितोपारिसस्परः। प्रातः स्नात्वा विधानेन सन्ध्याकर्मं समाप्य च पूजागृहं ततो गत्वा चक्रराजं समर्चयेत। विद्यां जपेत सहस्रं त्रिशतं शतमेव वा रहस्य नाम साहस्रमिदं पश्चात् पठेन्नरः। जन्म मध्य सकृचापि य एवं पठते सुधिः तस्य पुण्यफलं वद्य शृणु त्वं कुम्भसम्भवः। गङ्गादि सर्वतीर्थेषु यस्नायात् कोटिजन्मसु कोटिलिंग प्रतिष्ठायां तु यः कुर्याद् विमुक्तते। कुरुक्षेत्र तु यो दद्दा कोटिवारं रविग्रहे कोटि सौवर्णभाराणां स्तोत्रियेषु द्विजन्मसु यः कोटिहयमेघानामाहरिङ्गरोदसी आचरेत् कोपकोटिर्यो निर्जले मरुभूतले। दुर्भिक्षे यः प्रतिदिनं कोटिब्राह्मणभोजनम् श्रद्धया पर्या कुर्यात् सहस्र परिविस्तरान् तत्पुण्यं कोटिगुणितं लभेत् पुण्यममुत्तमम्। रहस्य नाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात् रहस्य नाम साहस्रे नामेकमपि यः पठेत्। तस्य पापानि नश्यन्ति महान्यपि न संशयः। नित्यकर्माननुष्ठानान् निषिद्धकरणादपि यत् पापं जायते पुष्यं तत्सर्वं नश्यति ध्रुवम्। बहुनात्र किमुक्तेन शृणु त्वं कुम्भसम्भवः। अत्रेकनाम्नो या शक्ति पातकानां निवर्तने। तन्निवर्त्यमघं कर्तुं नालं लोकाश्चतुर्दश। यस्तत्त्वा नाम साहस्रं पापहानिमपीप्सति। स हि शीतनिवृत्त्यर्थं हिमशैलं निषेवते। भक्तो य कीर्तये नित्यम् इदं नाम सहस्रकम्। तस्मै श्रीललितादेवी प्रीतिं प्रयच्छति। अकीर्तयनिदं स्तोत्रं कथं भक्तो भविष्यति। नित्यं सङ्कीर्तनाशक्त कीर्तयेत् पुण्यवासरे। सक्रान्तो विषुवे चैव स्वजन्म त्रितयने। नवम्यं वा चतुर्दश्यां सीतायां शुक्रवासरे। कीर्तये नाम साहस्रं पौर्णमासं विशेषतः। पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकां पञ्चोपचारे सम्पूज्यं पठे नाम सहस्रकम्। सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यं च विन्दति। अयमायुष्करो नाम प्रयोगकल्पनोदिता। ज्वरार्तं शिरसि स्पृष्ट्वा पठेन्नाम सहस्रकम्। तत्क्षणात् प्रशमं याति शिरच्छोतो ज्वरोऽपि च। सर्वे व्याधिनिवृत्त्यर्थे स्पर्श्वा भस्म जपेदिदम्। तद्भस्म धारणादेव नश्यन्ति व्याधयक्षणात्। जलं सम्मन्त्रकुम्भस्थं नाम सहस्रतो मुने। अभिषिच्येद्ग्रहस्थान् ग्रहा नश्यन्ति तत्क्षणात्। सुधासागरमध्यस्थं ध्यात्वा श्रीललिताम्बिकां यः पठे नाम साहस्रं विषं तस्य विनश्यति। वन्द्यानां पुत्रलाभाय नाम सहस्रमन्त्रितं। नवनीतं प्रदद्यातो पुत्रलाभो भवेद्ध्रुवम्। देव्या पाशेन सम्बद्धामाकृष्टामङ्कुशेन च ध्यात्वा अभीष्टं श्रियं च रात्रौ पठेन्नाम सहस्रकम्। आयात स्वपमेस्याद्य यद्यप्यन्तं पुरङ्गता। राजा कर्षणकामज्र वश्यदिमुखः। त्रिरात्रं य पठे नित्यं देवी ध्यानान तत्परः। स राजा पारवश्येन मातङ्गं वा तुरङ्गमम्। आरुह्य याति निकटं दासवत् प्रणिपत्य च। तस्मै राज्यं च कोशं च दद्यादेव वशङ्गतः। रहस्य नाम साहस्रं यः कीर्तयति नित्यशः। तन्मुखालोकमात्रेण मुह्ये लोकत्रयं मुने। यत्स्विदं नाम साहस्रं सत्कृत् पठति भक्तिमान्। तस्य ये शत्रवस्ते संनिहन्ता सर्वेश्वरः। यो वा विचारं कुरुते नाम सहस्रपाठके। निवर्तं तृतीयं हन्यन्तं वै प्रत्यङ्गिरा स्वयम्। ये क्रूर दृष्ट्वा वीक्षन्ते नाम सहस्रपाठकम्। तेन अन्धान् कुरुते विप्रं स्वयं मार्ताण्डभैरवः। धनं यो हरते चोरो नाम सहस्रजापिनः। यत्र कुत्र स्थितं वापि क्षेत्रपालो निहन्ति तम्। विद्यासु कुरुते वादं यो विद्वान् नापजापिना। तस्य वाक्स्तम्भनं सद्य करोति नकुलेश्वरी। यो राजा कुरुते वैरं नाम सहस्रजापिनः। चतुरङ्गबलं तस्य दण्डिनी संहरे स्वयं। य पठे नाम साहस्रं षण्मासं भक्तिसंयुतः। लक्ष्मी चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे। मासमेकं प्रतिदिनं त्रिवारं यः पठेन्नर। भारती तस्य जिह्वाग्रे रङ्गे नृत्यति नित्यसः। यस्यैकवारं पठति पक्षमेकं मतन्द्रितः। मुह्यति कामवशगा मृगाक्षस्य वीक्षणात्। यः पठे नाम साहस्रं जन्ममध्ये सकृन्नरः। तद्दृष्टिगोचरा सर्वे मुच्यन्ते सर्वकिल्बिषैः। यो वेति नाम साहस्रं तस्मै देयं द्विजन्मने। अन्नवस्त्रं धनं धान्यं नान्यभ्यस्तु कदाचन। श्रीमन्त्रराजं यो वेति श्रीचक्रं यः समर्चति। यः कीर्तयति नामानि सन्तत्प्राप्तं विदुर्बुधः। तस्मै देयं प्रयत्नेन श्रीदेवी प्रीतिमिच्छिता। न कीर्तयति नामानि मन्त्रराजं न वेति यः। पशुतुल्यस्य विघ्नेयस्तस्मै दत्तं निरर्थकम्। परेक्ष्य विद्याविदोषस्तेभ्यो दद्वा द्विचक्षणः। त्रिमन्त्रराजसदृशो यथा मन्त्रो न विद्यते। देवता ललिता तुल्या यथा नास्ति घटोद्भवः। रहस्य नाम साहस्रं तुल्या नास्ति तथा स्तुतिः। लिखित्वा पुस्तके यस्तु नाम सहस्रमुत्तमम्। समर्चे सदा भक्त्या तस्य तुष्यन्ति सुन्दरे। बहुनात्र किमुक्तेन शृणु त्वं कुम्भसम्भवः। नानेन सदृशं स्तोत्रं सर्वतन्त्रेषु विद्यते। तस्मादुपासको नित्यं कीर्तयेदिदमादरात्। एभिर्नाम सहस्रेषु चक्रं यो समर्चयेत्। पद्मेर्वा तुलसी पुष्पे कलहारे वे कदम्बके। चम्पके जाति कुसुमे मल्लिका करवीरके। उत्पल्ले बिल्वपत्रेर्वा कुन्दकेसरपाटलेः। अन्ये सुगन्धि कुसुमे केतकी माधवी मुखे। तस्य पुण्यफलं वक्तुं न शक्नोति महेश्वरः। सा वेति ललिता देवी सुचक्रार्चनं फलम्। अन्ये कथं विज्ञानिना ब्रह्मद्या स्वल्पमेधसः। प्रतिमासं पौर्णमासामेभिर्नाम सहस्रकै। रात्रो यश्चक्रराजस्थम् अर्चेत् परदेवताम्। स एव ललितरूपस्तद्रूपा ललिता स्वयं। न तयोर्विद्यते भेदो भेदकृत् पापकृत् भवेत्। महानवम्यं यो भक्तं श्रीदेवीं चक्रमध्यगाम्। अर्चये नाम साहस्रेस्तस्य मुक्तिकरे स्थिता। यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत्। चक्रराजे महादेवी तस्य पुण्यफलं शृणु। सर्वान् कामान् वाप्येऽहं सर्वसौभाग्यसंयुतः। पुत्रपौत्रादिसंयुक्त भुक्ता भोगान् तथेप्सितान्। अन्ते श्रीललिता देव्या सायुज्यमति दुर्लभम्। प्रार्थनीय शिवाद्यश्च प्राप्नोत्येव न संशयः। यः सहस्र ब्राह्मणानां मेभिर्नाम सहस्रकै। समर्च भोजयेद् भक्त्या पायसापूपषड्रसे। तस्मै प्रीणाति ललिता सुसम्राज्यं प्रयच्छति। न तस्य दुर्लभं वस्तु त्रिषु लोकेषु विद्यते। निष्काम कीर्तयेद्यस्तु नाम सहस्रमुत्तमम्। ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात्। धनार्थी धनवाप्नोति यशोर्थी प्राप्नुयाद्यश। विद्यार्थी चाप्नुयाद् विद्यात् नाम सहस्रकीर्तनात्। नानेन सदृशं स्तोत्रं भोगमोक्षप्रदं मुने। कीर्तनीयमिदं तस्मात् भोगमोक्षार्थिभिर्नरेः। चतुराश्रम निष्ठेश्च कीर्तनीयमिदं सदा। स्वधर्म समनुष्ठानं वैकल्प्य परिपूर्तये। कलो पापे कबहुले धर्मानुष्ठानवर्जिते। नामानुकीर्तनं मुक्त्वा नृणां नान्यन् परायणम्। लौकिकात्वजनान्नाम्नां विष्णुनामेकमुत्तमम्। विष्णुनाम सहस्राच शिवनामेकमुत्तमम्। शिवनाम सहस्राश्च देव्यनामेकमुत्तमम्। देवी नाम सहस्राणि कोटिशः सन्ति कुम्भज। तेषु मुख्यं दशविधं नाम सहस्रमुच्यते। रहस्य नाम सहस्रम् इदं श्रेष्ठं दशस्वपि। तस्मान् सङ्कीर्तये नित्यं कलिदोषनिवृत्तये। मुख्यं श्रीमातृनामेति न जानन्ति विमोहिता। विष्णुनाम परा केचित् शिवनाम परापरे। न कश्चिदपि लोकेषु ललिता नाम तत्परः। एनान्यदेवता नाम कीर्तितं जन्मकोटिषु। तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने। चरमे जन्मनि यथा श्रीविद्योपासको भवेत्। नाम सहस्रपाठस्य तथा चरमजन्मनि। यथैव विरला लोके श्रीविद्या राजवेदिने। तथैव विरला गुह्य नाम सहस्रपाठका। मन्त्रराज जपश्चैव चक्रराजार्चनं तथा। रहस्य नाम पाठश्च नाल्पस्य तपसः फलम्। अपठन्नाम सहस्रं प्रणयेद्यो महेश्वरीं। सचक्षुषा विना रूपं पश्यदेव विमूढधिः। रहस्य नाम सहस्रं त्यक्त्वा यसिति कामुकः। स भोजनं विना नूनं शून्यवृत्तिमभीप्सति। यो भक्तो ललिता देव्या स नित्यं कीर्तयेदिदं। नान्यथा प्रीयते देवी कल्पकोटिशतैरपि। तस्माद् रहस्य नामानि श्रीमातो प्रयतः पठेत। इति ते कथितं स्तोत्रं रहस्यं कुम्भसम्भवः। न विद्यावेदिने ब्रूया न भक्ताय कदाचन। यथैव गोप्या श्रीविद्या तथा गोप्यम् इदं मुने। पशुतुल्येषु न ब्रूया जनेषु स्तोत्रमुत्तमम्। यो ददाति विमूढात्मा श्रीविद्यारहिताय तु। तस्मै कुप्यन्ति योगिन्यः सोऽनर्थः सुमहास्मृतः। रहस्यानाम साहस्रं तस्मात् सङ्गोपहेदिदम्। स्वतन्त्रेण मया नोक्तं तवापि कलशोद्भव। ललिता प्रेरणादेव मयोक्तं स्तोत्रमुत्तमम्। कीर्तनीयम् इदं भक्त्या कुम्भयोने निरन्तरम्। तेन तुष्टा महादेवी तवाभीष्ट प्रदास्यति। सुत उवाच। इत्युक्त्वा श्रीहयग्रीवो ध्यात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदय सद्य पुलकितो भवेत्। इति श्रीब्रह्माण्डपुराणे ललितोपाख्याने श्रीहयग्रीवगतसंवादे श्रीललितासहस्रनाम स्तोत्रफलनिरूपणनाम तृतीय। ॐ तत्सत्। श्रीमा ललिताम्बिकारपणमस्तु। ॐ श्रीमा दुर्गा पराम्बार्पणमस्तु।